वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये प्रत्याहाराह्निके किमर्थं मुखनासिका वचनौ अनुबध्येते, किमिदम् अक्षरं, किमर्थं वर्णोपदेशः कर्तव्यः इति एतान् अवशिष्टान् पाठ्यांशान् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति किमर्थं मुखनासिकावचनौ उभौ अनुबध्येते इति प्रथमः अंशः। यमगणनम् इति सूत्रे मकारः वर्तते, झभै इति सूत्रे यकारः वर्तते, किमर्थम् उभौ अनुबध्येते इति। द्वितीयः अंशः हलो यमां यमिलोपः। तत्र यं प्रत्याहारः वर्तते तत्र का वा गतिः। तृतीयः अंशः पुमः खय्यं परे, अं परे खयि अम् इति प्रत्याहारः मकारेण कृतः, तत्र का स्थितिः। ततः ङमो ह्रस्वादचि ङमुन्नित्यं, ङमः ङमुट् उभयत्र मकारेण प्रत्याहारः वर्तते, तत्र किं कार्यम् इति। त्रिषु स्थलेषु न्यासः कर्तव्यः इति समाधानम् उक्तम्। तदनन्तरं ङमः ङमुट् इत्यत्र संख्यातानुदेशः कथम् इति विचारः। तदनन्तरं प्रत्याख्यानस्य कुत्र तात्पर्यम् इति। अनन्तरम् अंशः किमिदम् अक्षरम्, अक्षरशब्दस्य का वा व्युत्पत्तिः। अन्तिमः अंशः कुतः वर्णोपदेशः कर्तव्यः इति। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। यमगणनम् इति सूत्रे अनुबन्धः मकारः वर्तते, झभै इति सूत्रे यकारः वर्तते। कुतः मकारयकारयोः अनुबन्धकरणम्। यकार एव पर्याप्तः भवति, यमगणन झभै इति वक्तुं शक्यते किल। मकारः मास्तु इति प्रश्नः। यदि मकारः न भवति तर्हि मकारेण प्रत्याहाराः कृताः। तादृश प्रत्याहार घटितानि यानि सूत्राणि वर्तन्ते तत्र किं कार्यम् इति प्रश्नः। कुत्र इत्युक्तौ ङमो ह्रस्वादचि ङमुन्नित्यं, तत्र हलो यमां यमिलोपः, तत्र एवमेव ङमो ह्रस्वादचि ङमुन्नित्यं, ङम् मकारेण प्रत्याहारः वर्तते, हलो यमां यमिलोपः, तत्रापि मकारेण यम् इति प्रत्याहारः वर्तते। पुमः खय्यं परे, तत्रापि अम् इति प्रत्याहारः वर्तते। एवं रीत्या ते प्रत्याहार शब्दाः वर्तन्ते। तद्घटित सूत्रेषु किं कार्यम् इति प्रश्नः। तत्र हलो यमां यमिलोपः, पुमः खय्यं परे, ङमो ह्रस्वादचि ङमुन्नित्यं, तत्र सर्वत्रापि न्यासः कार्यः इति समाधानम् उक्तम्। ततः ङमो ह्रस्वादचि ङमुन्नित्यं इत्यत्र आगम आगमिनोः वैषम्यं वर्तते। अतः यथासङ्ख्यसूत्रस्य कथं प्रवृत्तिः इति प्रश्नः। तस्य विचारः पाठ्यांशे क्रियते। तदनन्तरं प्रत्याख्यानं क्रियते किल। प्रत्याख्यानस्य कुत्र तात्पर्यम् इति अंशः अपि विव्रियते। अन्यः अंशः किमिदम् अक्षरम्। येनाक्षर समाम्नायम्
अक्षरसमाम्नायः वर्णसमाम्नायः इति व्यवहारः वर्तते कस्याः चतुर्दशसूत्र्याः तत्र अक्षरशब्दस्य का वा व्युत्पत्तिः इति किमिदमक्षरम् इति भाष्यव्याख्यानसन्दर्भे प्रदर्शिता वर्तते न क्षरम् अक्षरं न क्षरं विद्यात् अक्षरं न क्षरं नाम नाशरहितम् इति अक्षरम् अविनाश्यर्थपरतया तत्र अक्षरशब्दः व्याख्यातः कथं क्षिधातुः वर्तते अथवा क्षरधातुः वर्तते यदि क्षिधातुः तदानीं किं कार्यं डरच् प्रत्ययः औणादिकः डरच् प्रत्ययः औणादिकः इति क्षिधातुः डित्वसामर्थ्यात् टिलोपः अनन्तरं नया समासः यदि क्षरधातुः तर्हि पचादित्वात् अच् प्रत्ययः अक्षरम् एवम् अक्षरशब्दः अविनाश्यर्थपरः अयं शब्दः ब्रह्मणि मुख्यः शब्दे गौणः अयं विचारः तत्र कृतः तदनन्तरम् अक्षरशब्दस्य अन्या व्युत्पत्तिः अशुव्याप्तौ तस्मात् सरप्रत्यये सरन् इत्यपि पाठः वर्तते अश्नोतेः सरः अक्षरं सर इति नित्करणे नित्वप्रयुक्तस्वरापत्तिः इति विचारः कृतः अतः सरः इति भवतु अशधातोः सरप्रत्यये अक्षर शब्द निष्पत्तिः व्यापकत्वम् अर्थः एवं द्विधा व्युत्पत्तिः प्रदर्शिता तदनन्तरं प्रत्याहाराह्निके अन्तिमः अंशः कुतः वर्णोपदेशः कर्तव्यः अयं पूर्वमेव विचारः कृतः पस्पशाह्निके किमर्थः वर्णोपदेशः इत्युक्तौ पुनः विचारः कुतः क्रियते कश्चन विशेषः प्रतिपाद्यते कञ्चन विशेषं प्रतिपादयितुं पुनः अत्र विचारः क्रियते अन्ते चतुर्दशसूत्र्याः श्रुतित्वेन व्यवहारः वर्तते इति अन्तिमः अंशः पाठ्यांशे विव्रियते यमगणनानां नासिका च इति किल या मा ङा ना न एते अनुनासिकवर्णाः मुखनासिका वचनोऽनुनासिकः अनुनासिक संज्ञा विधायकं सूत्रम् मुखसहित नासिकया उच्चार्यमानः वर्णः अनुनासिक संज्ञः भवति इति किल यमगणनानां नासिका च या मा ङा ना न एते अनुनासिक संज्ञकाः पूर्वं कः विचारः कृतः ऐवन् सूत्रे नकारः वर्तते लन् सूत्रेऽपि नकारः वर्तते द्विवारं कुतः अनुबध्यते अयं नकारः इति विचारः पूर्वं कृतः इदानीम् अस्मिन् पाठ्यांशे विचार्यते यमगणनं तत्र अनुबन्धः मकारः वर्तते जभै तत्र सूत्रे अनुबन्धः यकारः वर्तते मकार यकारयोः अनुबन्धकरणम् उभयोरपि अनुबन्धकरणं किमर्थम् इति प्रश्नः क्रियते एकस्य अनुबन्धस्य प्रत्याख्याने तात्पर्यं तत्र भाष्यं वर्तते किमर्थमिमौ मुखनासिकावचनौ उभौ अनुबध्येते कथं वर्तते किमर्थम् इमौ मुखनासिकावचनौ उभौ अनुबध्येते न यकार एव अनुबध्येत इति मुखनासिकावचनौ
मुखसहिता नासिका मुखनासिका मुखनासिका वचनं ययोस्तौ मुखनासिका वचनौ वचनं नाम स्थानं मुखनासिका वचनं ययोस्तौ नाम अनुनासिक वर्णाः परन्तु किमर्थं यमौ इति वर्तते इदमा कयोः परामर्शः इति संशयः अनुनासिक वर्णयोः परामर्शः कर्तव्यः अनुनासिक वर्णाः यमादयः बहवः सन्ति तर्हि कयोः परामर्शः इति संशयः तत्र भाष्ये किं वर्तते किमर्थं यमौ मुखनासिकावचनौ उभौ अनुबध्येते इति अस्ति अनुबध्येते इति पदग्रहणेन तत्र अनुबन्धयोः उभयोः मकार यकारयोः ग्रहणं केन इदं शब्देन एवञ्च यमौ उभौ नाम मकार यकारौ उभौ कुतः अनुबध्येते तर्हि किं कार्यं न यकार एव अनुबध्येत केवलं यकार एव भवतु मकारस्य का वा आवश्यकता यमगणन जभञ् तर्हि प्रश्नः भवति यदि मकारः न क्रियेत अनुबन्धत्वेन तर्हि मकारेण तत्र तत्र प्रत्याहाराः कृताः कुत्र कुत्र गमो ह्रस्वादचि गमुन्नित्यम् इत्यादिषु तत्र का वा गतिः इति प्रश्नः जायते तस्य प्रश्नस्य समाधानं वक्तव्यं भाष्ये कथं यानि मकारग्रहणानि यदि मकारः मास्तु न यकार एव अनुबध्येत यदि केवलं यकार एव स्यात् तर्हि कथं मकार प्रत्याहार घटितानि यानि सूत्राणि वर्तन्ते तेषां का वा गतिः कुत्र कुत्र हलो यमां यमिलोपः पुमः खय्यं परे गमो ह्रस्वादचि गमुन्नित्यम् अत्र किं कार्यं पाणिनि सूत्राणि एवं वर्तन्ते अं प्रत्याहार घटितानि वर्तन्ते यदि मकारः प्रत्याख्यायेत तर्हि तत्र किं कार्यम् इत्युक्तौ तत्रापि न्यासः कर्तव्यः कथं हलो यमां यमिलोपः यमः स्थाने यञ् अमः स्थाने अञ् हलो ययां ययिलोपः पुमः खय्यं परे पुमः खय्यञ् परे गमो ह्रस्वादचि गमुन्नित्यम् ङयो ह्रस्वादचि ङयुन्नित्यम् इति एवं रीत्या न्यासः कर्तव्यः इति कस्य अभिप्रायः प्रत्याख्यातुः अभिप्रायः इदं प्रत्याख्यानं सिद्धान्तिवचनं वा अथवा एकदेशीवचनं वा इति अस्मिन् पाठ्यांशे निर्णेतव्यः तदेव अत्र विव्रियते प्रथमतः संशयः भवति नाम मकारेण यः प्रत्याहारः वर्तते तद्घटितम् एकं सूत्रं स्वीकुर्मः हलो यमां यमिलोपः हलः यमां यमि लोपः यमां यमि यमाम् इति षष्ठी विभक्तिः षष्ठ्यन्तं पदं यमि इति सप्तम्यन्तं पदं तत्र हलः परस्य यमः यमि परे किं विधीयते लोपः विधीयते कथं विकल्पतया विधीयते हलो यमां यमि लोपः इति किल तत्र यं प्रत्याहारः वर्तते यमां
इति षष्ठ्यन्तस्थले यं प्रत्याहारः वर्तते सप्तम्यन्तस्थलेपि यमि तत्रापि यं प्रत्याहार यमि इति प्रत्याहारः वर्तते। यदि केवलं यकार एव भवति तर्हि तत्र यमां यमि इति उभयोः का वा गतिः इति प्रश्नः। तस्य समाधानम् उच्यते। तत्रापि न्यासः क्रियते। कथं? हलो ययां ययि लोपः हलः यमाम् इत्यस्य स्थाने ययाम् इति न्यासः क्रियते। यमि इत्यस्य स्थाने ययि इति न्यासः क्रियते। एवञ्च दोषः नास्ति, न्यासः कृतः इत्युक्तौ तत्र सन्देहः शङ्का उदेति। इदानीं हलो ययि इति किल, ययां ययि इति यदि यं प्रत्याहारः तर्हि यमगणनं हयवरट् यकारमारभ्य यमगणनं पर्यन्तमेव भवति। यदि ञकारेण प्रत्याहारः तर्हि जभञ् नाम झकारः भकारः उभावपि वर्णौ यञ् प्रत्याहारे प्रविष्टौ। तर्हि जभयोरपि यञ्त्वं वर्तते। तर्हि झकारे परे भकारे वा परे ययः झकारस्य भकारस्य च लोपः प्रवर्तते किल इति प्रश्नः जायते। कस्मिन् पक्षे? न्यासपक्षे। हलो ययां ययि इति पक्षे झपर झकारस्य भपर भकारस्य च लोपः इति। तस्य समाधानम् उच्यते। तत्र कथं वर्तते? हलो ययां ययि लोपः इति। ततः पूर्वतनं सूत्रं जलाञ्जशोन्ते जस्वविधायकं सूत्रं। कस्मिन् अध्याये? त्रिपाद्याम्, अष्टमाध्याये। त्रिपाद्यां पूर्वं सूत्रं भवति जलां जश् झषि अथवा जलाञ्जशोन्ते। तदनन्तर सूत्रं भवति हलो ययां ययि लोपः। इदानीं पूर्वत्रा सिद्धं को वार्थः? सपाद सप्ताध्यायीं प्रति त्रिपाद्य सिद्धा। अयमेकः अंशः। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। इदानीं त्रैपादिक कार्यद्वयम्, एकं जस्त्वम् अपरः लोपः। जस्त्वे कर्तव्ये परस्य त्रैपादिकस्य लोपस्य असिद्धत्वम्। एवञ्च प्रथमतः झलिपरे जलां झषोन्ते अथवा जलाञ्जश् झषि। प्रथमतः जस्त्वं प्रवर्तते। झकारस्य जकारः भकारस्य बकारः। एवञ्च झपर झकारः नास्ति, भपर भकारः नास्ति, जब जबयोः ययित्वं नास्ति। अतः हलो ययां ययि लोपः इति न्यासकरणेपि दोषः नास्ति इति। पुनः अन्यत्र दोषः शङ्क्यते, अन्यत्र सूत्रे। कुत्र? पुमः खय्यं परे इति। पुमः खयि अंपरे। अंपरे इति बहुव्रीहिः ज्ञायते किल? अं परः यस्मात् सः अंपरः, तस्मिन् अंपरे। कस्य विशेषणं? खयि। अंपर खयि परे। अंपर खयि परे किं विधीयते? पुमः ऋत्वं विधीयते। पुंस्कोकिलः
इत्युदाहरणम् अत्र अंपरे इत्यत्र मकारेण प्रत्याहारः अंपरे अत्र का वा गतिः इति प्रश्नः तत्रापि पूर्ववत् समाधानम् उच्यते कथं पुमः खय्यं परे इति अस्ति किल अमः स्थाने ऐ इति न्यासः क्रियते पुमः खय्यं परे नाम पुमः खयि ऐ परे खयि परे पुमः ऋत्वं भवति एवं पाणिनिसूत्रस्य न्यासः क्रियते इति तदानीं शङ्का क्रियते इदानीं यकारेण प्रत्याहारः उक्तः तर्हि यकारेण प्रत्याहारः इत्युक्तौ जभै इति सूत्रान्तर्गत यकारेण प्रत्याहारः तर्हि ऐ प्रत्याहारे जभयोरपि प्रवेशः तदानीं झपर खयि परे भपर खयि परे पुमः मकारस्य ऋत्वं प्राप्नोति इति पुनः प्रश्नः भवति कुतः ऐ प्रत्याहारे जभयोः प्रविष्टत्वेन ऐ परे खयि परे इत्युक्तत्वेन झकार पर खयि परे भकार पर खयि परे पुमः ऋत्वं प्रसज्येत एवं रीत्या शङ्का कृता तस्य समाधानम् उच्यते पूर्वत्र सिद्धं जलां जशोन्ते इति पूर्वतनं सूत्रं त्रिपाद्यां पुमः खय्यं परे इति परसूत्रम् एवञ्च त्रिपाद्यां पूर्वत्र सिद्धं त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धं भवति किल एवञ्च जलाञ्जशोन्ते इति जस्त्वे कर्तव्ये पुमः खय्यं परे इति ऋत्वशास्त्रम् असिद्धं भवति अतः प्रथमतः किं प्रवर्तते जस्त्वं प्रवर्तते झकारस्थाने जकारः भकारस्थाने बकारः एवञ्च झकार पर खय् नास्ति भकार पर खय् नास्ति केवलं ज ब एवञ्च झपर खयि परे भपर खयि परे पुमः ऋत्वं प्रसज्येत इति दोषस्य अत्र अवकाशः नास्ति पुनः अन्यत्र दोषः शङ्क्यते ngamo hraswadaci ngamunnityam ngamaha hraswat aci ngamut nityam ngamaha hraswat parah yah ngam tadantam yat padam tatah parasya aca ngamudagamasyat iti kila hraswat parah yah ngam iti तदंतं यत्पदम नाम गमंतं यत्पदम ततः परस्य कस्य गमुडागमः विधीयते अचः गमुडागमः विधीयते उदाहरणं प्रत्यङ्गात्मा प्रत्यङ्ग आत्मा प्रत्यङ्ग इति ह्रस्वात् परः यः गम तदंतं यत्पदम प्रत्यङ्ग ततः परः अच् आकारः तस्य गमुडागमः इत्युक्तौ साम्येन तत्र नकारः भवति अथवा यथासंख्यं नकारः भवति तत्र प्रत्यङ् नकारे कृते प्रत्यङ्गात्मा इति अत्र प्रश्नः जायते नमः इति पञ्चम्यन्तं मकारघटितं पदं वर्तते मकारेण प्रत्याहारः कृतः ततः ngमुट् तत्रापि आगमस्थलेपि ngम् इति वर्तते तत्र का वा गतिः इति प्रश्नः भवति तत्रापि न्यासः क्रियते कथं ngम् स्थाने यकारेण प्रत्याहारः ngै ngमुट् स्थाने यकारेण प्रत्याहारः ngयुट् ngयो ह्रस्वादचि ngयुन्नित्यम् इति एवं रीत्या
तत्र प्रत्याहारः नाम न्यासः क्रियते इति। पुनः अत्र शङ्का भवति, झकार पूर्ववदेव शङ्का, ह्रस्वात् परः यः ङै, इदानीं ङै प्रत्याहारे अन्तर्गतौ झकार भकारौ, एवञ्च ह्रस्वात् परः यः ङै इत्युक्तौ झकारः भकारो वा, तदन्तं यत् पदं झान्तं पदम् अथवा भान्तं पदं, ततः परस्य अचः ङयुडागमः प्राप्नोति, अर्थात् झकारः प्राप्नोति भकारो वा प्राप्नोति। नाम यदि झान्तं पदं झकारः प्राप्नोति ततः परस्य अचः, यदि भान्तं पदं ततः परस्य अचः भकारः प्राप्नोति। न्यासे दोषः वर्तते किल इत्युक्तौ अत्रापि असिद्धत्वेन वार्यते। कथं? जलाञ्जशोन्ते इति सूत्रं त्रिपाद्यां वर्तते, इदमपि गमुडागमविधायकं सूत्रं त्रिपाद्यां वर्तते। अतः त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। असिद्धत्वात् प्रथमतः किं प्रवर्तते? झत्वं प्रवर्तते। एवञ्च पदान्ते झकारः नाम ह्रस्वात् परः यः ङै इत्युक्तौ झकारो वा भकारो वा न भवति, ततः परस्य अचः झकारस्य भकारस्य वा प्रसक्तिः नास्ति इति। एवं रीत्या अयमपि दोषः वारितः। ङमो ह्रस्वादचि इति सूत्रस्य स्थाने ङमो इति न ङयो ह्रस्वादचि ङयुन्नित्यम् इति न्यासः कृतः। तर्हि तत्र शङ्का क्रियते, ङै इत्युक्तं तर्हि झकारस्य भकारस्य च झलाञ्जशोन्ते इति सूत्रेण जस्त्वं प्रवर्तते इत्युक्तं। तर्हि किं भवति? ह्रस्वात् परः यः ङै इत्युक्तौ ङयः इदानीं कति वर्तन्ते इत्युक्तौ केवलं त्रयः इति किल। ङ न न झ नागच्छतः। कुतः? जस्त्वेन झकारस्य झकारः, जस्त्वेन भकारस्य बकारः। अतः आगमिनः कति वर्तन्ते? गणनाः। ङै प्रत्याहारान्तर्गताः केवलं त्रयः। इदानीम् आगमाः कति सन्ति? ङमुट् ङयुट्। ङयुट् इत्युक्तौ ङ न न झ भ कति सन्ति? पञ्च सन्ति। आगमाः पञ्च वर्तन्ते, आगमिनः त्रयः वर्तन्ते। कथं? यत्र संशयः भवति तत्र कस्य स्थाने कः आदेशः इति यत्र संशयः भवति तत्र संशयनिवर्तकं सूत्रद्वयं वर्तते। एकं सूत्रं तावत् स्थानेन्तरतमः, इदानीं तस्य सूत्रस्य अत्र प्रसक्तिः नास्ति। द्वितीयं सूत्रं तावत् यथासङ्ख्यमनुदेशः समानाम् इति। यथासङ्ख्यम् अनुदेशः समानाम्, समसङ्ख्याकः विधिः यथासङ्ख्यं भवति इति। समसङ्ख्याकः यथासङ्ख्यम् अनुदेशः अनुदिश्यते इति। अनुदेशः नाम पश्चात् उच्चार्यते इति। यत्र स्थानिनां नाम उद्देश्यकोटिप्रविष्टानां विधेयकोटिप्रविष्टानाम् अथवा अनुवाद्यानां समसङ्ख्याकत्वं तत्र
इदं सूत्रं प्रवर्तते। एकम् उदाहरणम्। इको एणचि इक्पदेन कति गृह्यन्ते जातिपक्षे? इ उ रु लु चत्वारः गृह्यन्ते। एण्पदेन या वा रा ल अत्रापि चत्वारः। स्थानिनः चत्वारः, आदेशः अपि चत्वारः। समसंख्याकत्वेन इको यथासंख्यमनुदेशः समानाम्। नाम प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः इति। परन्तु प्रकृते आगमिनः गणनाः त्रयः वर्तन्ते। एवम् आगमाः पञ्च वर्तन्ते। कथं तत्र समसंख्याकत्वं नास्ति, संख्यातानुदेशः नाम यथासंख्यमनुदेशः समानाम् इति सूत्रं कथं प्रवर्तते? ङकारस्य ङकारः इति ङकारस्य ङान्तं यत्पदं ततः परस्य अचः ङकारः भवति इति कथम् इति शङ्का कृता। अत्र का शङ्का कृता? समसंख्याकत्वाभावेन कथं यथासंख्यसूत्रस्य प्रवृत्तिः इति। नाम शङ्ककस्य आक्षेपकस्य को वा आशयः, सिद्धान्तिनः कः आशयः इति प्रथमतः ज्ञातव्यम्। आक्षेपकः अभिप्रैति लक्ष्यसंस्कारकालिकं यत् संख्यासाम्यं वर्तते तदेव अत्र ग्राह्यम् इति। नाम प्रक्रिया सर्वापि संपूर्णा। तदानीं लक्ष्यसंस्कारकाले परिनिष्ठितकाले यत् संख्यासाम्यं वर्तते तदेव यथासंख्यसूत्रप्रवृत्तौ निमित्तम्। एकम् उदाहरणं स्वीकुर्मः। झ्यान्तं पदं ततः परस्य अचः झकारः कुतो न भवति इति किल प्रश्नः। परन्तु झकारस्य किं प्राप्नोति? झलाञ्जशोन्ते इति सूत्रेण झकारः प्राप्नोति। एवञ्च लक्ष्यसंस्कारकाले जभौ नस्तः। लक्ष्यसंस्कारकाले कौ भवतः? जबौ भवतः। एवञ्च संख्यासाम्यं नास्ति इति शङ्कितुः आशयः। परन्तु सिद्धान्तिनः को वा आशयः? प्रतिपत्तिकालिकमेव संख्यासाम्यं ग्राह्यम् इति। नाम यथासंख्यसूत्रप्रवृत्तौ प्रतिपत्तिकालिकं संख्यासाम्यं। प्रतिपत्तिकालिकं ङयो ह्रस्वादचि ङयुन्नित्यम्। ङै प्रतिपत्तिकाले, प्रतिपत्तिः नाम ज्ञानं, ङै बोधकाले ङै प्रत्याहारेण के वर्णाः बोध्यन्ते इत्युक्तौ ङै प्रत्याहारेण कति बोध्यन्ते? पञ्च बोध्यन्ते। नाम प्रतिपत्तिकाले आगमिनः अपि पञ्च, आगमाः अपि प्रतिपत्तिकाले पञ्च, अतः संख्यासाम्यं वर्तते इति मनसि कृत्य इदं समाधानम्। परन्तु तुष्यतु दुर्जनन्यायेन समाधीयते। किं समाधीयते? येषाम् आगमानाम् आगमिनः सन्ति त एव भवन्तु। येषाम् आगमानाम्, केषाम् आगमानाम्? आगमाः के? ङ न न झ भ। येषाम् आगमानां पञ्चानां ये आगमिनः सन्ति के सन्ति इत्युक्तौ ङ न न त्रय एव सन्ति, त एव भवन्तु। ये सन्ति त एव भवन्तु। जकार झकार भकारौ पदान्ते न विद्येते।
अतः आगमावपि तत्र न भवतः इति तत्र भाष्ये सिद्धान्तिना समाधानम् उक्तम्। अत्र मकारः एवं रीत्या प्रत्याख्यातः। प्रत्याख्यानस्य तात्पर्यं किम्? तत्र अष्टाध्यायी 14 सूत्र मूलिका भवति। 14 सूत्राणि आश्रित्य अष्टाध्यायी प्रवृत्ता वर्तते। 14 सूत्र्याः श्रुतित्वेन व्यवहारः। एवञ्च 14 सूत्रमूलक अष्टाध्याय्याः पारायणेन फलं जायते। अतः पाणिनिसूत्रस्य न्यासः अथवा माहेश्वर सूत्रस्य सूत्रघटक वर्णस्य प्रत्याख्यानं तत् संगच्छते वा इति प्रश्नः जायते। भाष्यकारैः तत्र तत्र प्रत्याख्यानं क्रियते। प्रकृते मकारस्य प्रत्याख्यानम् अथवा क्वचित् अन्ग्रहणम् अपरिभाष्यं कुत्र अनुदित सवर्णस्य च प्रत्ययः अन्ग्रहणं प्रत्याख्यातम्। एवं रीत्या तत्र तत्र प्रत्याख्यानं क्रियते, क्वचित् न्यासः क्रियते। तर्हि प्रत्याख्यानं संगच्छते वा इति प्रश्नः भवति। प्रत्याख्यानमित्युक्तौ तन्मास्तु, तस्य प्रयोजनं नास्ति, तस्य पारायणं मास्तु, तस्य अध्ययनं मास्तु इति तत्र न तात्पर्यम्। 14 सूत्रमूलक नाम श्रुतिमूलक अष्टाध्याय्याः पारायणेन फलद्वयं जायते। एकं दृष्टं फलम्, अन्यत् अदृष्टं फलम्। यत्र दृष्टं फलमपि वर्तते, अदृष्टं फलं तावत् सर्वत्र वर्तते पारायणेन। यदि यत्र प्रत्याख्यानं क्रियते तत्र कोवार्थः दृष्टं फलं नास्ति। नाम मकारः प्रत्याख्यातः, मकारस्य दृष्टं फलं नास्ति इत्यत्र तात्पर्यं। नाम सः भ्रान्तः, अतः मकारः मास्तु अथवा अन्ग्रहणं मास्तु इति न। तस्य कोवार्थः दृष्टं फलं नास्ति। किञ्चित् अत एव लघुशब्देन्दुशेखरे नागेशभट्टेन तत्र किमुक्तं? यमगरणम् इत्यत्र मकारप्रत्याख्यानपरभाष्यन्तु किम् अदृष्टार्थमेव तदुच्चारणम् उत दृष्टार्थमपि इत्येवं विचारपरम्। स्पष्टं लिखितं तत्र। मकार प्रत्याख्यानपर भाष्यस्य कुत्र तात्पर्यं वर्तते? अस्य मकारस्य दृष्टफलं वर्तते, अदृष्टफलमपि वर्तते, अदृष्टफलं वर्तते, दृष्टफलमपि वर्तते वा इत्यत्र तात्पर्यम्। अर्थात् मकारः प्रत्याख्यातः नाम दृष्टफलं नास्ति इति। सर्वत्र प्रत्याख्यानम् एवं परमेव इति स्वयं तत्र नागेशभट्टः तत्र विवरणं करोति। प्रत्याख्यान ग्रंथ विवरण संदर्भे एवं विवरणं ददाति। प्रत्याख्यानस्य सर्वत्र तत्रैव तात्पर्यम् इति। भाष्ये इको एणचि इति सूत्रे भाष्ये भाष्यकारैः किमुक्तं? सामर्थ्ययोगात् न हि किञ्चिदत्र पश्यामि शास्त्रे यदनर्थकं स्यात्। पश्यामि शास्त्रे यदनर्थकं स्यात्। किञ्चित् किञ्चित् दृष्टादृष्टार्थवत्, किञ्चित् शुद्ध अदृष्टार्थवत्। नाम कस्यचित् दृष्टं प्रयोजनं वर्तते, अदृष्टं प्रयोजनमपि वर्तते। किञ्चित् शुद्ध अदृष्टार्थवत् केवलम् अदृष्टफलकमेव भवति। सर्वदा अनर्थकं किञ्चिदपि नास्ति इति स्वयं भाष्यकारैरेव
प्रतिपादितं स्पष्टतया उक्तम्। एवं वृद्धिरादैच् इति सूत्रे भाष्ये वर्णेनाप्यनर्थकेन न भवितव्यं किम यथा शास्त्रेण एकोऽपि वर्णः अनर्थकः न भवति एतावत् परिमाणकं शास्त्रं नाम सूत्रम् अनर्थकं कथं भवितुमर्हति इति। अर्थात् प्रत्याख्यानस्य सर्वदा प्रत्याख्याने तात्पर्यं नास्ति, दृष्टं फलं नास्ति इत्यत्रैव तात्पर्यं। पुनः भाष्यकारैः उक्तम् अस्य ज्ञाने सर्ववेदपारायणजं पुण्यं फलं जायते। अस्य पारायणे नाम अष्टाध्याय्याः ज्ञाने अथवा पारायणे सर्ववेदपारायणजन्यं फलं लभ्यते इति। सर्ववेदपारायणेन यत् फलं लभ्यते अस्याः पारायणेन तत्फलं लभ्यते। किमत्र कारणं? छान्दोग्यश्रुतिरपि वर्तते वेदानां वेदः इति। एवञ्च सर्वत्र प्रत्याख्यानस्य एतादृशमेव तात्पर्यमिति अवश्यं ग्राह्यम्। प्रत्याहाराण्यके अन्यः अंशः किमिदमक्षरम् इति। किमिदमक्षरं परमेश्वरेण अनुगृहीता या चतुर्दश सूत्री वर्तते तस्याः श्रुतित्वेन व्यवहारः वर्तते। अक्षरसमाम्नायः इति व्यवहारः वर्तते किल। अक्षरसमाम्नायः आम्नाय समाम्नाय शब्दौ कुत्र प्रयुज्येते? पूर्वमुक्तं वेदे अक्षरसमाम्नायः इति। अक्षरशब्दस्य का वा व्युत्पत्तिः इति प्रश्नः जायते। तस्य समाधानम् उच्यते किमिदम् अक्षरम् इति शङ्कायाः अक्षरं न क्षरं विद्यात्, अक्षरं न क्षरं विद्यात् इति। अक्षरशब्दः द्विधा व्युत्पादितः। क्षिधातोः अक्षरशब्दस्य निष्पत्तिः, क्षरधातोरपि अक्षरशब्दस्य निष्पत्तिः। कथं? यदि क्षिधातुं स्वीकुर्मः न क्षीयते इति। औणादिकः डरच् प्रत्ययः दित्वसामर्थ्यात् टिलोपः। टिलोपे क्षरम् इति रूपं सिद्ध्यति। ततः नया समासः भवति। अथवा क्षरधातुः तस्मात् पचादित्वात् अच् प्रत्यये क्षरशब्दस्य निष्पत्तिः। न क्षरम् अक्षरम् अविनाश्यर्थपरतया अयम् अक्षरशब्दः व्याख्यातः। अयम् अक्षरशब्दः ब्रह्मणि मुख्यः भवति। लोके वर्णे अक्षरशब्दः व्यवह्रियते, अतः शब्दे अयं गौणः भवति। तत्र भर्तृहरिणा उच्यते अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः अक्षरम् अविनाशि विना नाशरहितम् इति। नाम शब्दब्रह्मणः प्रतिपादने अत्र किमुक्तं भर्तृहरिणा? अनादिनिधनं ब्रह्म, ब्रह्म नाम शब्दाख्यं ब्रह्म, अक्षरं न क्षरम् अक्षरम् इति भर्तृहरिणापि उपपादितम्। एतदेव। परन्तु अनादिनिधनम् उत्पत्तिविनाशरहितं पुनः अक्षरम् इत्युक्तौ तत्रापि ते अनादिनिधनशब्देनैव अयमर्थः लभ्यते। पुनः
अक्षरशब्दस्य प्रयोगः कुतः इत्युक्तौ अनन्तरभाष्येन अस्य शब्दस्य यः अर्थनिर्णये संशयः वर्तते तस्य संशयस्य निवृत्तिः भवति। तत्र अक्षरशब्दस्य व्यापकत्वम् अर्थः। अस्मिन् अर्थे अत्र अनादिनिधनम् इति कारिकायाम् अयं शब्दः प्रयुक्तः। शब्दब्रह्मवादिनः वैयाकरणाः नाम स्फोटवादिनः शब्दस्य नित्यत्वम् अंगीकुर्वन्ति। कस्य शब्दस्य? वाचकस्य शब्दस्य वाच्यस्य अर्थस्य नित्यत्वम् अंगीकुर्वन्ति वैयाकरणाः। नैयायिकाः योऽयं वाचकः शब्दः योऽयं वाच्यः अर्थः उभयोरपि अनित्यत्वम् अयं भेदः। वैयाकरणमते शब्दस्य अनित्यः शब्दोऽपि अस्ति, परन्तु अनित्यः शब्दः कः? श्रोत्रेन्द्रियग्राह्यः यः शब्दः भवति ध्वन्यात्मकः भवति सः अनित्यः। तस्य प्राकृतध्वनिः इति नाम। तेन शब्देन योऽयं हृदि स्थः शब्दः व्यज्यते सः नित्यः वाचकः। वैयाकरणमते वाचां चातुर्विध्यं वर्तते। नाम चतस्रः वाचः चत्वारः शब्दाः। कथं? परा, पश्यन्ति, मध्यमा, वैखरी इति। परा कथं एते शब्दाः नाम ध्वन्यात्मकः शब्दः कथं बहिरागच्छति इति प्रश्नः। एवं शरीरं वर्तते। नाभेः अधोदेशे प्राणवायुः नाम प्राणवायुः शरीरान्तः सञ्चारी प्राणवायुः सर्वत्र वर्तते, परन्तु नाभेः अधोदेशे नाम मूलाधारः इत्युच्यते। तत्र यः वर्तते मूलाधारे तस्य नाम वर्तते परा इति। तदेव शब्दब्रह्म, पराख्यं शब्दब्रह्म। एवञ्च पराख्यस्य शब्दब्रह्मणः स्थानं किं भवति? मूलाधारः, नाभेः अधोदेशः। सः कथं वर्तते? यदा पद्मं मुकुलितं भवति, मुकुलितावस्थायां पद्मं कथं वर्तते? एवं वर्तते, एवं वर्तते। एवं रीत्या प्राणवायुः अपि एवं अधोदेशे नाम उन्मुखः न भवति, अधोमुखतया तिष्ठति सर्वत्र सर्वेषामपि। यदा शब्दः उच्चारणीयः इति इच्छा जायते, इच्छया प्रयत्नं करोति, तेन प्रयत्नेन कश्चन संस्कारः जायते। एवञ्च प्रयत्नेन संस्कृतः प्राणवायुः एवं वर्तते किल नाभेः अधोदेशे। यदा संस्कृतः भवति एवं वर्तते। मुकुलितं पद्मम् एवं वर्तते, विकसितं पद्मम् एवं वर्तते। यदा विकसितं भवति नाम ऊर्ध्वमुखः भवति तदानीं वायुः अधः गन्तुं नैव शक्यते। यदा एवं वर्तते तर्हि ऊर्ध्वम् आगन्तुं प्रभवति। तर्हि यदा पराख्यः मूलाधारे विद्यमानः शब्दः नाभिप्रदेशम् आगच्छति तदानीं तस्य नाम वर्तते पश्यन्ति। योगिभिः ज्ञातुं शक्यते न तु अस्माभिः। ततः अयं हृदयदेशं प्रति आगच्छति। तस्य नाम मध्यमा इति। मध्यमा वाक् अस्माभिरपि श्रोतुं शक्यते। कदा? यदा कर्णपिधाने एवं क्रियते। कर्णपिधाने अथवा ध्यानसन्दर्भे कश्चन
अंतः शब्दः अस्माभिः श्रोतुं शक्यते एवं क्रियमाणे स च मध्यमा शब्दः तस्यैव व्यवहारः स्फोटः इति। अनन्तरम् अयं मुखदेशं प्रति आगच्छति कण्ठतः, अनन्तरम् अयं प्राणवायुः उपरि गच्छति, उपरि गन्तुं नैव प्रभवति, क्लोज्ड् भवति, उपरि गन्तुं न प्रभवति, पुनः अत्यन्तं वेगेन तत्र ताडनं भवति, पुनः मुखे अन्तः प्रविशति, मुखे अन्तः प्रविश्य तत्तत् स्थानेषु प्रविशति, कंठादिषु ताल्वादिषु स्थानेषु अन्तः प्रविशति। यदा अन्तः प्रविष्टः एवं युचु यशानां तालु ऋटुरशानां मूर्ध बहिरागच्छति। बहिरागतः ध्वन्यात्मकः शब्दः, सः शब्दः अस्माभिः श्रोतुं शक्यते। तेन अयं मध्यमाख्यः शब्दः अभिव्यज्यते इति अनयोः व्यङ्ग्यव्यञ्जकभावः सम्बन्धः। अक्षरशब्दस्य अन्या व्युत्पत्तिः उच्यते अश्नोतेर्वा सरः अक्षरम् इति। अश्नोतेर्वा सरः, सर इति प्रत्ययः अशू व्याप्तौ, तस्मात् अश्नुते व्याप्नोति इति व्युत्पत्त्या अश् धातोः अशेः सरः औनादिकः सरप्रत्ययः। इत्थम् अश् धातोः अक्षरशब्दस्य निष्पत्तिः। अत्र पाठभेदोऽपि वर्तते, सरप्रत्ययो वा सरन् प्रत्ययो वा इति। यद्यपि भाष्ये अश्नोतेर्वा सरः इति वर्तते, तदनन्तरं सरन् इति पाठोऽपि वर्तते। तत्र भेदः भवति, यदि सरन् प्रत्ययः नित् भवति, अतः नित्वप्रयुक्तस्वरापत्तिः दोषः, अतः सरप्रत्ययः न तु सरन् प्रत्ययः इति विचारः अपि तत्र तत्र व्याख्यानेषु दृश्यते। प्रत्याहारान्निके अन्यः अंशः किमर्थः वर्णोपदेशः, वर्णोपदेशस्य किं प्रयोजनम् इति। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति किल मंगलश्लोकः। वैयाकरणानां परमेश्वरस्य अनुग्रहेण एतादृशी चतुर्दशसूत्री पाणिनिना प्राप्ता वर्तते। एवञ्च चतुर्दशसूत्री मूलकत्वेन अष्टाध्याय्याः तादृशं महत्त्वं वर्तते। तत्र प्रश्नः क्रियते, किमर्थम् उपदेशः क्रियते? अयं विचारः पूर्वमपि आगतः। कथं किमर्थः वर्णानाम् उपदेशः पस्पशाह्निके आगतः। वृत्तिसमवायार्थः उपदेशः। किमिदं वृत्तिसमवायार्थ इति? वृत्त्यर्थः समवायः, वृत्तिसमवायः। शास्त्रप्रवृत्त्यर्थं समवायः वर्णानाम् आनुपूर्व्येण सन्निवेशः इति। एवं तत्र अनन्तरमुक्तम् अनुबन्धकरणार्थश्च इति। ततः उक्तम् इष्टान् वर्णान् बोत्स्यामहे। एवं रीत्या तत्रैव विशेषतया विचारः कृतः। पुनः अत्र वर्णोपदेशः किमर्थः इति विचारः, अस्य विचारस्य किं प्रयोजनम् इति कञ्चन विशेषं प्रतिपादयितुं पुनः अत्र विचारः क्रियते। किमुक्तं वर्णज्ञानं वाग्विषयः यत्र च ब्रह्म वर्तते इति। वर्णज्ञानं वाग्विषयः। वर्णज्ञानं नाम वर्णाः ज्ञायन्ते येन तत् वर्णज्ञानं। वर्णाः ज्ञायन्ते येन इत्युक्तौ अत्र
చతుర్దశ సూత్ర మూలక పాణినీయ వ్యాకరణం. వర్ణజ్ఞానపదేన కిం గ్రాహ్యం? పాణినేః వ్యాకరణం. కుతః? చతుర్దశ సూత్ర మూలకత్వేన వర్ణజ్ఞానం భవతి. వర్ణాః అనేన జ్ఞాయంతే. అతః వర్ణజ్ఞానం నామ శాస్త్రం. తత్ శాస్త్రం అష్టాధ్యాయీ. తత్ర యత్ర చ బ్రహ్మ వర్తతే ఇతి. కా సా వాక్ इति प्रश्नः. वर्णज्ञानं वाग्विषयः इति किल. वर्णज्ञानं वाचः विषयः. का सा वाक् इति पुनः प्रश्नः. तस्य समाधानं किमुक्तं? यत्र च ब्रह्म वर्तते. यत्र च वाचि ब्रह्म नाम वेदः. वेदः शब्दराशिः. यत् शब्दाख्य ब्रह्मणः प्रतिपादकम् इदं व्याकरणम्. एवञ्च वर्णोपदेशस्य प्रयोजनत्रयं वर्तते. तदर्थम् इष्टबुद्ध्यर्थं लघ्वर्थम् इति. तदर्थं नाम ब्रह्मप्राप्त्युपायभूत शब्दप्रतिपादक शास्त्रे प्रवृत्त्यर्थम् इति. एवञ्च शब्दब्रह्मणि निष्णातः परं ब्रह्म अधिगच्छति इति. एतावत्पर्यन्तं दृष्टं फलम् उक्त्वा अदृष्टं फलम् उच्यते. किमिति? भाष्येव एवम् उक्तं वर्तते. सोऽयमक्षरसमाम्नायः वाक्समाम्नायः. वाक्समाम्नायः वाचां संग्रहोपायः. वाक्समाम्नायः नाम वाचां संग्रहोपायः. पुष्पितः. पुष्पितः दृष्टफलेन पुष्पितः. फलितः अदृष्टफलेन फलितः. चन्द्रतारकादिवत् प्रतिमण्डितः. चन्द्रतारकादिवत् वर्णैः प्रतिमण्डितः शब्दराशिः. एवञ्च ब्रह्म प्रतिपादकः अक्षरसमाम्नायः. अतएव अस्य ब्रह्मराशित्वेन व्यवहारः वर्तते. तत्रैव उक्तम् अक्षरसमाम्नायाध्येतृपुत्रवत्वेन च मातापित्रोः स्वर्गे च पूजा भवति इति. इयं चतुर्दशसूत्री नन्दिकेश्वरकृत काशिकायां ब्रह्मपरताया अपि व्याख्याता वर्तते. एका यथा अकारो ब्रह्मरूपः स्यात् निर्गुणः सर्ववस्तुषु चित्कलाम् इं समाश्रित्य जगद्रूपः उणीश्वरः. अकारः ब्रह्मरूपः निर्गुणः. अयं मायाम् आश्रित्य सगुणः जातः इति. एवं रीत्या ऐवुन् इत्यादीनि चतुर्दश सूत्राणि ब्रह्मपरतया व्याख्यातानि वर्तन्ते.